शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृत गीताश्रवणाय सर्वेषां स्वागतम्। अद्य वयं सप्तदशाध्यायस्य सिंहावलोकनं कुर्मः। सिंहावलोकनम् इत्युक्ते अध्यायस्य सारग्रहणम् अथवा अध्यायस्य सारपरीक्षणं सारपरिशीलनम् इदानीं कुर्मः इति। गतकक्ष्यायां अन्तिमश्लोकाः अपि अन्तिमश्लोकत्रयं पठितमासीत् खलु। इदानीम् अस्माभिः अध्यायस्य सारः अध्याये किमुक्तम् इति द्रष्टव्यमस्ति। अध्यायस्य नाम यथा वयं जानीमः श्रद्धात्रयविभागयोगः इति। त्रिविधा श्रद्धा वर्तते इति दृष्टम् अस्माभिः। श्रद्धा इति किं शास्त्रेषु किम् उच्यते? गुरुवेदान्तवाक्येषु विश्वासः श्रद्धा इति वेदान्तशास्त्रे किं वदामः? गुरुवेदान्तवाक्येषु विश्वासः श्रद्धा इति वदामः। कस्मात् कारणात् श्रद्धा अपेक्षिता? सर्वेषु कार्येषु श्रद्धा अपेक्षिता एव। सर्वे बहु अनेषां सर्वेषां जनानां तामसान् विहाय सर्वेषां जनानां श्रद्धा वर्तते। तामसानामपि वर्तते, तामसी प्रकृतिः वर्तते खलु, तामसी श्रद्धा इत्यपि वर्णिता अस्ति अत्र। अतः सर्वेषां जनानां श्रद्धा वर्तते। यथा कश्चित् सैन्टिस्ट् भवति, सैन्टिस्ट् लोकसङ्ग्रहार्थं यत्किमपि तत्र अन्वेष्टुम् इच्छति, सः अत्यन्तं श्रद्धया करोति, कार्यं करोति। एवमेव अन्यः अन्यः कश्चित् सैन्टिस्ट् भवति, शास्त्रज्ञः भवति, सः लोकविनाशार्थं कर्माणि करोति, लोकविनाशार्थं श्रद्धया एव करोति, श्रद्धया एव कर्म कर्म करोति। यथा वुहान् लैब्स् चैना मध्ये वैरस् सृजनार्थं यथा कर्माणि कृतवन्तः सैन्टिस्ट्, एवं उत्तमाः जनाः, अधमाः जनाः, असुराः, राक्षसाः सर्वेपि श्रद्धया कर्माणि कुर्वन्ति। वेदान्तमार्गे अथवा साधनमार्गे श्रद्धा कीदृशी श्रद्धा अपेक्षिता इत्युक्ते गुरुवेदान्तवाक्येषु विश्वासः। यदा शास्त्रज्ञः श्रद्धया कर्माणि करोति तदा फलं दृश्यते तत्र अग्रिमकाले कालान्तरे दृष्टफलं वर्तते तत्र। परन्तु अत्र दृष्टफलं न वर्तते, अदृष्टं फलम्। अदृष्टं फलम् इत्युक्ते चित्तशुद्धिपर्यन्तं दृष्टफलमेव। स्वर्गप्राप्तिः इत्यादि चिन्तयामः चेत् स्वर्गप्राप्तिविषये वयं न जानीमः, अदृष्टफलमेव। परन्तु मोक्षप्राप्तिः इत्यपि, मोक्षप्राप्तिः इति अनुभवसिद्धमेव। मोक्षप्राप्तिः इति अनुभवसिद्धा स्थितिः एव सा स्थितिः। तावत्पर्यन्तम् अयं ज्ञानी वा न, एतावत्पर्यन्तम् एतावत्पर्यन्तं ज्ञानप्राप्तिः न जाता इति चिन्तनीयं वा? कथं कः ज्ञानी, कः ज्ञानी नास्ति इति न इति क्लेशाय भवति वक्तुम्। अयं वस्तुतः ज्ञानी वा, आत्मज्ञानी वा न वा इति वक्तव्यं चेत् क्लेशाय एव भवति। तस्य वर्तनं दृष्ट्वा, तस्य व्यवहारं, लोकव्यवहारे सः कथं वर्तते इति दृष्ट्वा अयं ज्ञानी इति वक्तुं शक्नुमः। किञ्चित् वक्तुं साहसं कुर्मः। अवश्यम् अयं ज्ञानी इति सर्टिफिकेट् दातुं न शक्नुमः, परन्तु ओ अयं ज्ञानी, अयम् उत्तमः इति वक्तुं शक्नुमः। परन्तु सः आत्मनि एव जानाति, आत्मनि एव यदि तस्य कर्तृत्वभावना वर्तते चेत्, अहं कर्ता इति किञ्चिदपि कर्तृत्वभावना वर्तते चेत् तस्य ज्ञानित्वं न सिद्ध्यति। अतः अत्र वेदान्तसाधनमार्गे अस्माभिः अस्माकं किं तत्र श्रद्धा अपेक्षिता अस्ति। श्रद्धा अपेक्षिता अस्ति। गुरुवाक्येषु श्रद्धा, वेदान्तवाक्येषु श्रद्धा। अस्मिन् मार्गे त्वं गच्छसि चेत् फलं लप्स्यसे इति। अस्मिन् मार्गे नद्याः कूले आम्रफलानि सन्ति इति गुरुः वदति। नदीं तीर्त्वा अत्र गन्तव्यं। सन्ति वा न वा इति चिन्तनीयम् इति शङ्का भवति चेत् फलानि न लभ्यन्ते। शङ्कां विहाय गुरुः अस्माकं किं
शुभचिन्तकः इति यः गुरुः वदति अथवा यत् शास्त्रं यत् गुरुः वदति यत् शास्त्रं वदति तत्सर्वं सत्यमेव विश्वासः करणीयः मया श्रद्धया आचरितव्यम् इति बुद्ध्या यदि अहं गच्छामि चेत् फलं प्राप्नोमि एव। एवं श्रद्धा अस्ति एवमस्ति। अनन्तरं च श्रद्धा वित्तो भूत्वा अत एव वेदान्तशास्त्रे किमुक्तं श्रद्धा वित्तो भूत्वा इति एतद्वाक्यमपि मया उक्तमासीत् खलु। बृहदारण्यकोपनिषदि एकं वाक्यं वर्तते शान्तो दान्तः उपरतः तितिक्षुः शान्तः दान्तः अर्थात् क्षमा दम इत्यादि सम्पन्नः। एवमेव उपरतः उपरतिः क्षमा दम उपरतिः तितिक्षा इत्यादि सर्वे सन्ति खलु। उपरतः तितिक्षुः अनन्तरं च श्रद्धा वित्तो भूत्वा श्रद्धा वित्तं वर्तते। कस्मिन् मार्गे कुत्रचित् गन्तव्यं चेत् वित्तं धनम् अपेक्षितमस्ति। अस्मिन् मार्गे साधनमार्गे किं धनं कीदृशं धनम् अपेक्षितमस्ति इत्युक्ते श्रद्धा एव धनमस्ति तत्र। श्रद्धा वित्तो भूत्वा आत्मनि एव आत्मानं पश्यति अन्तःकरणे एव परमात्मानं पश्यति इत्युक्ते सर्वत्र अस्माकम् अन्तःकरणे सर्वेषां प्राणिनाम् अन्तःकरणे परमात्मचैतन्यमेव वर्तते परमात्मा एव वर्तते इति सर्वत्र ब्रह्मदृष्टिः सिद्ध्यति इति अत्र विषयः। अनन्तरं वेदेषु अन्यत्रापि वयं पश्यामः अन्यत्रापि श्रद्धायाः प्राधान्यं वयं श्रीरामस्य कथां जानीमः। श्रीरामः यदा उत्तररामचरिते सीताम् अरण्यं प्रति प्रेषयति अनन्तरं च यज्ञः करणीयः। यज्ञः इत्युक्ते तत् अश्वमेधयागः करणीयः। यागसमये पत्नी अपेक्षिता अस्ति। पत्नीं विना यज्ञः कर्तुं यागः न कर्तुं शक्यते। अत एव सा तत्र सुवर्णप्रतिमां पार्श्वे स्थापयित्वा तत्र प्रतिमां स्थापयित्वा तत्र यज्ञकार्यं करोति इति। अत्र श्रद्धा पत्नी इति उक्तम्। आत्मा यजमानः यजुर्वेदे एकं वाक्यं वर्तते तस्यैवं विदुषो यज्ञस्य आत्मा यजमानः श्रद्धा पत्नी शरीरं यज्ञम् इत्येवं दीर्घं वाक्यं वर्तते तत्र। अस्माकं शरीरमेव सर्वाण्यङ्गानि अपि शरीरस्य सर्वाण्यङ्गानि अपि यज्ञाय एव उत्पन्नानि इति भावनया शरीरं सर्वमपि अस्माकं वयं सर्वदा सर्वेषु कार्येषु यज्ञदृष्ट्या एव सर्वाणि कर्माणि करणीयानि इति तत्र यजुर्वेदे तैत्तिरीय आरण्यके वर्तते। एकं किम् एकः अनुवाकः एवं आत्मा यजमानः। आत्मा इत्युक्ते अन्तःकरणम् अन्तःकरणमिति नपुंसकशब्दः अत एव आत्मा इति शब्दः तत्र प्रयुक्तः। कस्मात् कारणात् इत्युक्ते श्रद्धा पत्नी खलु। पत्नी स्त्रीलिङ्गशब्दः श्रद्धा स्त्रीलिङ्गशब्दः अतः आत्मा इति पुंलिङ्गशब्दः अत्र प्रयुक्तः। परन्तु आत्मा शब्दस्य अर्थः अन्तःकरणमित्येव। अन्तःकरणम् अस्माकम् अन्तःकरणमेव वयमेव मम मनः अथवा अन्तःकरणम् अथवा आत्मा आत्मा शब्दस्य अनेके अर्थाः सन्ति खलु। आत्मा यजमानः श्रद्धा पत्नी। श्रद्धा नास्ति चेत् सः यज्ञः विफलमेव। श्रद्धा नास्ति चेत् सः यज्ञः विफलमेव। एवम् अनेकानि वाक्यानि सन्ति तत्र वेदेषु अपि। एवञ्च एवम् अत एव वयं वदामः धर्मे च अर्थे च कामे च नातिचरामि इति विवाहसमये पुरोहिताः तत्र वदन्ति खलु मन्त्रं वदन्ति वयं पुनः उच्चारणं कुर्मः धर्मे च अर्थे च कामे च इति। परन्तु मोक्षमार्गे पत्न्याः आवश्यकता नास्ति। मोक्षमार्गे एक एव गच्छति। पत्नी वा पतिः वा एक एव गच्छति। तदानीं जीवः इति पत्नी अपि जीवः एव पतिः अपि जीवः एव। यदि अहं साधनमार्गे अस्मि अहं जीवः मम पत्नी साधनमार्गे अस्ति चेत् सा अपि जीवः एव। जीवः इति पुंलिङ्गशब्दः श्रद्धा एव तत्र पत्नी। एवं पतिः वा पत्नी वा उभयोरपि श्रद्धा तत्र अपेक्षिता साधनमार्गे इति अत्र विषयः। एवं अनन्तरं चैत्र किं किं पश्यामः अस्मिन् अध्याये मुख्यतः श्रद्धा इत्युक्ते कीदृशी भवति त्रिविधा श्रद्धा भवति इति प्रथमम् उक्तमस्ति। श्रद्धा कुतः आगच्छति इत्युक्ते श्रद्धा कुतः आगच्छति कथं भवति इत्युक्ते द्वितीयश्लोके अस्य अध्यायस्य द्वितीयश्लोके श्लोकं पश्यामः। तत्र त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा इति उक्तमत्र।
स्वभावजा इति शब्दस्य शङ्कराचार्याणां भाष्ये किं दृष्टमासीत्? जन्मान्तरकृतः धर्मादिसंस्कारः मरणकाले अभिव्यक्तः इति अनन्तरं स्वभावः इति उच्यते इति। जन्मान्तरकृतः धर्मादिसंस्कारः, अनेकेषु पूर्वजन्मसु अस्माभिः अनेकानि कर्माणि कृतानि खलु। तेषां कर्मणां संस्काराः भवन्ति। संस्काराः एव इदानीम् अस्माकं स्वभावरूपेण परिणताः। एवम् अस्माकं स्वभावः कथम् उत्पन्नः इत्युक्ते अस्माकं पूर्वजन्मसु कृतानां कर्मणां वासनानां प्रभावेन अस्माकं स्वभावः तत्र इदानीम् उत्पद्यते, स्वभावः उत्पन्नः इति तत्र विषयः। एवं श्रद्धा एवं भवति। स्वभाववशात् एव श्रद्धा भवति खलु। स्वभावजा श्रद्धा इति, देहिनां सा स्वभावजा श्रद्धा इति द्वितीयश्लोके तत्र उक्तम्। एवं स्वभावः एवं भवति खलु। अस्माकं गुणानुसारेण एव अत्र स्वभावरूपेण अस्माकं श्रद्धा भवति। श्रद्धा अपि त्रिविधा इति उक्तमस्ति। यो यत् श्रद्धः स एव सः, या श्रद्धा यस्य सा यच्छ्रद्धः इति। सात्विका श्रद्धया युक्तः सात्विकः, सात्विक्या श्रद्धया युक्तः सात्विकः, राजस्या श्रद्धया युक्तः राजसः, तामस्या श्रद्धया युक्तः तामसः इति तत्र अस्माभिः दृष्टमासीत्। अनन्तरमपि सात्विका जनाः कथं वर्तन्ते, राजसा जनाः कथं वर्तन्ते, तामसा जनाः कीदृशान् पूजयन्ति इति। अत्र यजन्ते सात्विका देवान्, सात्विका जनाः देवान् पूजयन्ति, राजसाः यक्षरक्षांसि पूजयन्ति, प्रेताञ्च भूतगणाञ्च तामसाः पूजयन्ति इति तत्र अस्माकं गुणानाम् अनुसारेण अस्माकं देवाः भवन्ति। मया उक्तं खलु, यू टेल मी युवर गॉड, आई टेल यू व्हाट यू आर इति। मया न उक्तं, मम गुरुणा तत्त्वविदानन्द स्वामी महाशयाः वदन्ति, टेल मी युवर गॉड, आई टेल यू व्हाट यू आर इति। अस्माकं गुणानुसारेण एव अस्माकं देवाः भवन्ति। यदि मम देवः वदति तान् सर्वानपि हननं कुरु इति मम देवः वदति चेत् देवः न वदति, अहमेव वदामि इति। एवम् अनन्तरं किं, तपसः विषये एवं भवति, दानस्य विषये अपि एवं भवति। अशास्त्रविहितं घोरं तप्यन्ते तपोजनाः इति, दम्भ अहङ्कार संयुक्ताः इति अत्र विचारितमस्ति। अनन्तरं च प्रथमश्लोके एव अस्माभिः किञ्चित् चिन्तनीयमासीत्। प्रथमश्लोके मया विस्मृतः। प्रथमश्लोकः किमासीत्? अर्जुनस्य प्रश्नः मया विस्मृतः आसीत्, क्षम्यताम्। प्रथमश्लोकः कः आसीत् इत्युक्ते, ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण, सत्त्वम् अहो रजस्तमः इति। अत्र सत्त्वरजस्तमो गुणानां प्रसक्तिः तस्मिन्नेव सन्दर्भे अर्जुनस्य प्रश्नः वर्तते। पूर्वाध्याये इत्युक्ते षोडशाध्यायस्य अन्ते श्रीकृष्णः उक्तवान् खलु, तस्मात् शास्त्रं प्रमाणं ते इति श्रीकृष्णः उक्तवान् आसीत्। अर्जुनस्य मनसि शङ्का जायते। अनेके समाजे अनेके जनाः शास्त्रं न जानन्ति। केचित् जनाः एव शास्त्रं जानन्ति। शास्त्रम् इत्युक्ते वेदः। वेदं कति जनाः जानन्ति? वेदेषु ये विषयाः युक्ताः इति कति जनाः जानन्ति? अन्ये जनाः, बहवः जनाः सन्ति, तेषां का स्थितिः? ये जनाः शास्त्रं ज्ञात्वा शास्त्रमधीत्य, पूर्वस्मिन् काले बहवः जनाः वेदं पठन्ति स्म। पूर्वस्मिन् काले इत्युक्ते अस्माकं ग्रन्थेषु वयं पश्यामः खलु, द्विजाः सर्वेपि वेदाध्ययने अधिकारिणः आसन्। वेदाध्ययने अधिकारः द्विजानां सर्वेषाम् आसीत्। द्विजाः इत्युक्ते के? ब्राह्मणक्षत्रियवैश्याः इति त्रयः अपि द्विजाः एव। ब्राह्मणाः केचन 3% 4% इति, क्षत्रियाः प्रायः 8% वा 10% वा आसन्। अनन्तरं किं कृषकाः न वैश्याः इत्युक्ते के? बहवः जनाः, समाजे बहवः जनाः वैश्याः एव आसन्। वैश्याः इत्युक्ते कृषि, गौरक्ष्य, वाणिज्यम् इति त्रयः अपि सन्ति खलु। कृषि इत्युक्ते किं? व्यवसायः। व्यवसायक्षेत्रे कार्यं कुर्वाणाः क्षेत्राधिपतयः। कृषि, गौरक्ष्य, पशुपालनम् इत्यादि। वाणिज्यं,
विदेशेषु गत्वा वाणिज्यं करणीयम् इत्यादि। एते सर्वे अपि प्रायः पञ्च 50 वा 70 वा प्रतिशतम् आसन् इति भावयितुं शक्यते। केचन जनाः एव, अन्ये जनाः कर्मकराः आसन्। केचन जनाः कर्मकराः, लोहकारः, कश्चित् चर्मकारः, कश्चित् अन्यः कश्चित् इत्यादि कर्मकराः आसन्। अथवा गृहपरिचारकाः वा, भटाः वा, गृहपरिचारकाः, भटाः इत्यादि जनाः आसन्। एवं सर्वे द्विजातयः, ते वेदान् पठन्ति स्म, अर्थात् शास्त्रं जानन्ति स्म। अन्ये जनाः, बहवः जनाः शास्त्रम् अजानन्तः अपि आसन्। इदानीन्तनकाले इदानीन्तनकाले अस्य अध्यायस्य अत्यन्तं प्राधान्यं वर्तते। इदानीन्तनकाले कस्मात् कारणात् इत्युक्ते अस्माकं सर्वे जनाः तत्र अमेरिकादेशे वा, लण्डन् देशे वा, अन्यत्र वा, फ्रान्स् वा, आस्ट्रेलिया वा, अन्यत्र सर्वेषु देशेषु अस्माकं जनाः सन्ति। तेषां पूर्वजाः उत्तमाः पण्डिताः आसन्, उत्तमाः शास्त्रज्ञाः आसन्। शास्त्रज्ञाः इत्युक्ते वेदविदः आसन्। आचारे निष्णाताः, आचारे स्वधर्मे निष्णाताः आसन्। परन्तु अयं महाशयः अन्यस्मिन् देशे वसति। इदानीं शास्त्रं किमपि न जानाति। परन्तु दैववशात् कदाचित् श्रद्धा उत्पद्यते। श्रद्धा उत्पद्यते चेत् किं तस्य का स्थितिः? यदि शास्त्रं ज्ञात्वा एव कर्माणि करोति चेत् तव मोक्षप्राप्तिः, तर्हि सर्वेषां जनानां का स्थितिः? पूर्वस्मिन् काले अपि अनेके जनाः शास्त्रा अनभिज्ञाः आसन्। इदानीन्तनकाले बहुलाः जनाः शास्त्र अनभिज्ञाः एव सन्ति। तेषां का स्थितिः? अस्मादृशानां का स्थितिः इति सर्वे जनाः पृच्छन्ति खलु। डेमोक्रेसी मध्ये सर्वे जनाः पृच्छन्ति। अतः शास्त्रमपि अत्यन्तं किं दयालु इति वक्तुं शक्नुमः। शास्त्रम् अस्माकं ऋषयः दयालवः। शास्त्रम् अत्यन्तं दयालु वर्तते। अत एव शास्त्रं सर्वेषां जनानां हितं चिन्तयति। न केवलं ये जनाः वेदविदः सन्ति ते एव मोक्षं प्राप्नुवन्ति इति न वदति। येषां जनानां श्रद्धा वर्तते, श्रद्धावशात् सः चित्तशुद्धिं प्राप्नोति। यदा चित्तशुद्धिं प्राप्नोति तदा कस्मिंश्चित् मार्गे, उपनिषद्मार्गे एव इति न, उपनिषदां सारः किं पुराणेषु वा इतिहासेषु वा अस्ति खलु। तान् ज्ञात्वा, उपनिषत् अर्थात् पुराणग्रन्थान् ज्ञात्वा अथवा इतिहासादीन् ज्ञात्वा सः ज्ञानं प्राप्तुं शक्नोति। ज्ञानात् मोक्षं प्राप्तुं शक्नोति इति। सर्वे जनाः मोक्षे अधिकृताः इति खलु अस्माकं सिद्धान्तः। अत एव तत् अस्माभिः ज्ञातव्यं भवति। सर्वेषां ज्ञानाधिकारः वर्तते इत्यपि एकं वाक्यं मया पठितमासीत् शङ्करानन्दभाष्यात्। द्वितीयाध्याये द्वितीयश्लोके एव शङ्करानन्द लिखति, शास्त्रम् अजानन्तोऽपि वृद्धव्यवहारसन्दर्शनसमुत्पन्नया आस्तिक्यबुद्ध्या इति लिखन्ति ते। वृद्धव्यवहारसन्दर्शनेन, वृद्धव्यवहार इत्युक्ते मम पिता एवं कुर्वन् आसीत्, मम पितामहः अपि एवं कुर्वन् आसीत् इति तेषां व्यवहारम् अहं दृष्टवान्। अतः वृद्धव्यवहारसन्दर्शनेन समुत्पन्नया आस्तिक्यबुद्ध्या, इदानीम् अहम् अमेरिकादेशे अस्मि, अन्यत्र कुत्रचित् अस्मि, परन्तु बाल्यकाले अहं दृष्टवान् मम पिता एवं कुर्वन् आसीत्, मम पितामहः एवं कुर्वन् आसीत् इति। इदानीं मम मनसि आस्तिक्यबुद्धिः उत्पन्ना अस्ति। समुत्पन्नया आस्तिक्यबुद्ध्या यज्ञं दानं तपः इत्यादीनि आचरन्ति। तेषामपि ज्ञानाधिकारः। अनेन मार्गेण एव तेषां शमादि षट्कं सिद्ध्यति चेत् तेषामपि मोक्षाधिकारः भवति। तेषामपि अस्मिन् मार्गे एव श्रद्धया यदा ते आचरन्ति, इदानीं शमदमादि सम्पत्तिः प्राप्यते चेत् तेषामपि मोक्षाधिकारः वर्तते एव इति शङ्करानन्दानां व्याख्या वर्तते। एवम् अनन्तरं किम् अत्र अत्र सप्तमश्लोकादारभ्य आहारस्य विषये वर्णनमस्ति।
आहारः त्रिविधः आहारः इति। आहारः कस्मात् कारणात् मुख्यः इत्युक्ते आहारस्य प्राधान्यं किम् इत्युक्ते अन्नमयं हि सौम्यमनः इति। अन्नस्य विकारः एव मनः खलु। अत एव यद् अन्नं वयं खादामः तदनुसारमेव अस्माकं बुद्धिः भवति इति। यदि वयं राजसान्नं खादामः अस्माकं बुद्धिः अपि राजसी भवति। तामसान्नं स्वीकुर्मः तदानीम् अस्माकं बुद्धिः अपि तामसी भवति। एवं राजसबुद्धेः परिहरणाय तामसबुद्धेः परिहरणाय सात्विकबुद्धेः वर्धनाय सात्विकबुद्धेः वर्धनाय अस्माभिः आहारस्य स्वीकरणं करणीयम्। अर्थात् आहारं यदा वयं स्वीकुर्मः तदानीं तस्य परिणामं ज्ञात्वा आहारस्य स्वीकरणम् अपेक्षितमिति। अत्र वेजिटेरियन् नान् वेजिटेरियन् इति प्रसक्तिः नास्ति। तत्र श्रीकृष्णः कदापि एवं न वदति। तत्र रस्याः स्निग्धाः स्थिराः हृद्याः इत्येव वदन्ति। रस्याः रसोपेताः इति, स्निग्धाः इत्युक्ते आयिलि प्रघृतं क्षीरम् इत्यादीनि। ते एवमेव स्थिराः स्थिराः इत्युक्ते शरीर उपकारिणि उपकारहेतवः। शरीर उपकारहेतवः इत्युक्ते चिरकालस्थायिनः इत्युक्ते एण्ड्यूरेन्स् बिल्डिङ्ग् इति। एवमेव हृदयाः इत्युक्ते दुर्गन्धविरहिताः इत्यादि आहारमेव स्वीकरणीयमिति। अनन्तरं च आहारस्य अनन्तरं किं किं वर्णितं पुनः त्रिषु श्लोकेषु यज्ञविषये वर्णितः। यज्ञविषये वर्णनं कृतं। यज्ञः इत्युक्ते चित्तशुद्ध्यर्थं यानि यानि कर्माणि क्रियन्ते अथवा लोकसङ्ग्रहार्थं यानि यानि कर्माणि क्रियन्ते ते सर्वेपि तानि कर्माण्यपि यज्ञ इति शब्देन उक्ताः। परन्तु काम्ययज्ञाः अपि सन्ति केचन। परन्तु अस्मिन् मार्गे यः साधनमार्गे तिष्ठति साधनमार्गे यः स्थितः सः काम्यकर्माणि तेषां वर्जनं करोति। काम्यकर्माणि वर्जयित्वा यानि नित्यकर्माणि भवन्ति तान्येव सः आचरति। तत्रापि किम् अफलाकाङ्क्षिभिः यज्ञः विधिदुष्टः ये युज्यते। यदि विधिदुष्टः कश्चित् यज्ञः वर्तते। विधिदुष्टः इत्युक्ते शास्त्रेषु उक्तः अयं प्रशस्तः इदं प्रशस्तं कर्म इति शास्त्रेषु उक्तम्। अहम् एतत् कर्म करिष्यामि इति कश्चित् चिन्तयति। अत्रापि फलाकाङ्क्षी न भवति चेत् सात्विकः यज्ञः भवति। फलाकाङ्क्षिभिः विधिदुष्टः यष्टव्यमेव इदं मम कर्तव्यम् इति बुद्ध्या यः करोति। अतिथियज्ञः देवयज्ञः पितृयज्ञः इत्यादि कर्माणि पितृयज्ञः देवयज्ञः इत्यादि कर्माणि कर्तव्यानि इति भावनया करणीयानि इति। अत्रापि फलाकाङ्क्षां विना एव फलाकाङ्क्षां विहाय अनन्तरं किम् अनन्तरं राजसयज्ञः वर्तते। तत्र फलाभिसन्धिः वर्तते दम्भार्थम् अहं धर्मम् अनुतिष्ठामि इति सर्वत्र ख्यापनार्थं सर्वे जनाः जानन्तु अहं धार्मिकः इति बुद्ध्या। अनन्तरं च अन्यः वर्तते मन्त्रहीनम् अदक्षिणं कुत्सितं कर्म करोति। कुत्सितं विगर्हितं कर्म करोति। तत्र मन्त्रहीनं क्रियाहीनं भक्तिहीनं सर्वमपि भवति तत्र कर्म। एवं श्रद्धाविरहितं कर्म तामसं कर्म इति अत्र त्रयाणां यज्ञानां तत्र विभागः दृष्टः। अनन्तरं तपसः विषये 6 श्लोकाः सन्ति। वाचिकं तपः कायिकं तपः मानसं तपः इति त्रिविधं तपः। अनन्तरं च सात्विकं तपः राजसं तपः तामसं तपः इति त्रिविधं तपः इति। प्रथमं त्रीण्यपि चित्तशुद्धिकारणात् प्रथमत्रयम् इत्युक्ते वाचिकं तपः मानसं तपः कायिकं तपः एतत् त्रयमपि चित्तशुद्धिकारकं वर्तते। उदाहरणतया अत्र किं शारीरं तपः इत्युक्ते किं कश्चित् गुरुः आगच्छति कश्चित् वरिष्ठः आगच्छति उत्थाय तस्य आह्वानं करणीयं देव द्विज गुरु प्राज्ञपूजनं शौचं अस्माकं मनःशौचं अकुटिलत्वं शारीरं शौचं मानसं शौचम् आर्जवम् अकुटिलत्वं मम मनसि कुटिलत्वं मा भूत्। एवमेव ब्रह्मचर्यम् अहिंसा इत्यादीनि सर्वाण्यपि अहिंसा न केवलम् एतानि अपि तु अन्यानि अपि अस्तेय अपरिग्रह इत्यादीनि सर्वाणि सन्ति खलु।
शरीरेण निर्वर्त्यमानानि शरीरेण यानि यानि कर्माणि निर्वर्त्यमानानि तेषु सर्वेषु अपि शुद्धिः अपेक्षिता तदेव शारीरं तपः इति अनन्तरं वाचिकं तपः इत्युक्ते अनुद्वेगकरं वाक्यं कश्चित् आगच्छति दुर्भाष तत्र किं परुषभाषणं करोमि चेत् किं भवति अथवा किमपि अनादरेण वदामि अनादरेण वा किम् अथवा अपहास्यं कुर्वन् वा अहं वदामि अपहास्यं कुर्वन् अहं वदामि चेत् किं भवति राजसं भवति एव राजसं भवति अथवा तामसं भवति अनुद्वेगकरं वाक्यं सत्यं प्रियहितं चेत् स्वाध्यायाभ्यसनम् एतत् सर्वमपि वाङ्मयं तपः मम वाचि शुद्धता भवतु वाचि इत्युक्ते इन् मै वर्ड् शुद्धता भवतु एवमेव प्रियं सत्यं प्रियं हितं भवतु स्वाध्यायस्य अभ्यसनं भवतु अनुदिनम् एतत् भवति चेत् वाचिकं तपः एवमेव मनःप्रसादः आत्मविग्रहः इत्यादीनि सर्वाणि मानसं तपः भवन्ति अनन्तरं च सात्विक राजस तामसभेदेन त्रिविधं तपः उक्तम् वयं जानीमः इदानीं सात्विकं तपः इत्युक्ते किं श्रद्धा भवति किम् अफलाकाङ्क्षिभिः युक्तैः अफलाकाङ्क्षिभिः अत्र फलाकाङ्क्षा न भवति चेत् तत् तपः सात्विकं तपः इति उच्यते अनन्तरं च सत्कारमानपूजार्थं यत् क्रियते तानि सर्वाण्यपि तत्र राजसं तपः तपः वर्जनीयम् एवमेव तामसं तपः अपि वर्जनीयम् अनन्तरं च दानमपि दानविषये अपि त्रिविधं वर्तते तद् दानविषये दातव्यम् इति यद् दानं दीयते अनुपकारिणे मया एतत् मम कर्म मया एतत् करणीयं दक्षिणा दातव्या अस्मिन् समये दक्षिणा दातव्या अथवा किमपि अन्यत् दानं करणीयम् अनुपकारिणे दातव्यम् आगामिकाले मह्यं मम साहाय्यं करिष्यति इति भावनया न करणीयम् समयं विहाय इदानीं मया यत् करणीयं तत् मया करणीयम् देशे काले च पात्रे च इति देशे काले च पात्रे च इत्युक्ते न केवलं पुण्यक्षेत्रेषु इति यद्यपि भाष्ये पुण्यक्षेत्रेषु पुण्यकालेषु इत्यपि उक्तं अनेके सन्दर्भाः भवन्ति यदा कश्चित् रुग्णः अस्माकं पुरतः आगच्छति कश्चित् दरिद्रः तस्मै किमपि दातव्यम् अन्यः कश्चित् उत्तमः पण्डितः आगच्छति सोऽपि धनहीनः चेत् किञ्चित् धनसाहाय्यं करणीयम् अन्यत् यत्किमपि वा साहाय्यं करणीयम् एवं दानविषये अपि अस्माकं किं बुद्धिम् उपयुज्य तत्र निश्चयः करणीयः यदि सः पात्रः वा अपात्रः वा इति पात्रः इत्युक्ते डिसर्विङ्ग् इति यः सः पात्रः वा अपात्रः वा इति अस्माकं बुद्धिमाश्रित्य निश्चयः करणीयः अनन्तरं किम् आदेशकाले यद्दानम् एतत् सर्वमपि उक्तम् अन्तिमश्लोकत्रये ॐ तत्सदिति निर्देशः अन्तिमश्लोकेषु श्लोकत्रये इति न पञ्चश्लोकेषु वा षट् श्लोकेषु वा ॐ तत् सत् इति त्रयः शब्दाः उक्ताः त्रयः शब्दाः अपि ब्रह्मवाचकाः शब्दाः ॐ इति शब्देन ब्रह्म उच्यते तत् इति शब्देन ब्रह्म उच्यते सत् इति शब्देनापि ब्रह्म उच्यते त्रयः अपि शब्दाः ब्रह्मवाचकाः कस्मात् कारणात् एतदुक्तम् इत्युक्ते पूर्व अध्यायेषु विषयः कः पूर्वाध्यायेषु इत्युक्ते द्वितीयश्लोकादारभ्य वयं किं किं पश्यामः द्वितीय अध्यायादारभ्य द्वितीयश्लोकात् न द्वितीय अध्यायादारभ्य तत्र कर्मयोगविषये प्रसक्तिः आसीत् अनन्तरं च आत्मसंयमयोगे प्रसक्तिः आसीत् अनन्तरं च ध्यानयोगे प्रसक्तिः आसीत् भक्तिविषये प्रसक्तिः आसीत् तत्र सर्वत्रापि शास्त्रं ज्ञात्वा कर्माणि तत्र उक्तानि शास्त्रं ज्ञात्वा कर्मयोगः इत्युक्ते सः शास्त्रं ज्ञात्वा एव कर्माणि करोति इति तत्र विषयः शास्त्रं ज्ञात्वा अपि श्रद्धया करणीयः शास्त्रम् अज्ञात्वा अपि श्रद्धया करणीयः शास्त्रम् अज्ञात्वा करोति चेत् यदि श्रद्धा भवति चेत् श्रद्धायाः कारणेन तस्य कर्मणः साद्गुण्यं भवति इति अत्र विषयः पूर्वसु अध्यायेषु किं तेषां तत्रापि श्रद्धा वर्तते श्रद्धा सर्वत्र अपेक्षिता एव पूर्वाध्यायेषु कर्मयोगः कश्चित् वर्तते अथवा कश्चित् यज्ञं करोति
अथवा अन्यत् किमपि कर्म करोति शास्त्रोक्तविधिम् अनुसृत्य शास्त्रे शास्त्रम् एवं वदति इति ज्ञात्वा कर्माणि करोति। परन्तु अत्र अस्मिन् अध्याये प्रसक्तिः कीदृशी इत्युक्ते कश्चित् आचारं न जानाति परन्तु श्रद्धा वर्तते। श्रद्धया इदानीं यत्किमपि ज्ञात्वा केनापि रूपेण श्रद्धया करणीयमिति। यदा वयं शबरी कन्नप्प इत्यादि अस्माकं पुराणेषु अपि अनेकाः कथाः सन्ति। एवं यदि सर्वत्र किं वेदविदः केवलं ते वैदिकाः एव मोक्षं प्राप्नुवन्ति चेत् अन्येषां का गतिः इति प्रश्नः वर्तते खलु। अतः सर्वेषां जनानां मोक्षे अधिकारः वर्तते। सर्वे जनाः उत्तममार्गे आगच्छन्तु आगच्छेयुः इति चिन्तयन्नेव चिन्तयत् एव शास्त्रम् एवं वदति। सर्वे जनाः उत्तममार्गे आगच्छेयुः इति भावनया उत्तममार्गे आगत्य ते अपि चित्तशुद्धिं प्राप्य शमदमादीन् सम्पाद्य यदि ते शमदमादिकं प्राप्नुवन्ति तदा ते अपि मोक्षसाधने अधिकारिणः भवन्ति। न केवलं शमदमादिसम्पत्त्या अपि तु अनन्तरं च किञ्चित् आत्मविचारः अपि करणीयः खलु। आत्मविचारं कृत्वा मोक्षं प्राप्तुम् अधिकारिणः भवन्ति ते अपि। एवम् अत्र ओं तत्सत् इति निर्देशः कस्मात् कारणात् इत्युक्ते एते जनाः शास्त्रं न जानन्ति। यत्किञ्चित् वैगुण्यं वर्तते। वैगुण्यम् इत्युक्ते डिफेक्ट्, किमपि डिफेक्ट् वर्तते, कुत्रापि विगुणः भवति, तत् कर्म विगुणं भवति। विगुणम् इत्युक्ते सगुणं विगुणं। सगुणम् इत्युक्ते दट् विच् इस् पर्फेक्ट्। विगुणम् इत्युक्ते तत्र सगुणब्रह्म इति न चिन्तनीयं। सगुणब्रह्म इति अन्यः विषयः, प्रस्तावः एव, प्रसक्तिः एव अन्या प्रसक्तिः तत्र। सगुणं कर्म इत्युक्ते कर्म सम्यक् सञ्जातं, सम्यक् सुसम्पन्नमस्ति। यज्ञः सुसम्पन्नः अथवा श्राद्धं सुसम्पन्नम् इति वयं शृणुमः खलु। एवं यद्यपि तत्र किञ्चित् वैगुण्यं वर्तते, तत् वैगुण्यं परिहृतं भवति। कथम्? ओम तत् सत् इति शब्दानां प्रयोगेन तत् वैगुण्यं परिष्कृत तत्र अपगतं भवति इति अत्र विषयः। ओम तत्सदिति ब्रह्मणः निर्देशः यज्ञाश्च विहिताः पुराः इति ओम इति उदाहृत्य एव यज्ञदानतपःक्रियाः क्रियन्ते इति तत्र ओम कदा वक्तव्यं, सत् इति कदा उच्यते, एवमेव तत् तत् इति कदा उच्यते, सत् इति कदा उच्यते इति तत्र वर्णिता अस्ति। विस्तरेण अस्माभिः पूर्वकक्षायां दृष्टम्। सद्भावे साधुभावे च, साधुभावः इति पश्यन्तु अत्र अस्माकं शास्त्राणाम् उदारबुद्धिः अथवा दयालुता, अस्माकं शास्त्राणां दयालुता अत्र दृश्यते। किं साधुभावे च, कश्चित् पूर्व एतावत्पर्यन्तं साधुः न आसीत्, सच्चरित्रः न आसीत्, इदानीं दैववशात् सच्चरित्रः जातः, तस्यापि अत्र अवकाशः वर्तते मोक्षं प्राप्तुमिति। अत्र तद्भावे साधुभावे च सदित्येतत् प्रयुज्यते इति। एवं दया क्षमा इत्यादि गुणान् इदानीं प्राप्तवान् अस्ति अयं जनः। एवञ्च यज्ञे तपसि दाने च स्थितिः। स्थितिः इत्युक्ते तस्मिन् निष्ठा। यज्ञे निष्ठा, दाने निष्ठा। एकस्मिन् काले अहं दास्यामि, अन्य समयेषु न दास्यामि इति न। दाननिष्ठा इत्युक्ते यत्र यत्र उचितमिति सः चिन्तयति तत्र तत्र दातव्यमेव। यत्र तत्र तत्र यस्मिन् कस्मिन् समये एव यः कश्चित् पात्रः तत्र उपलभ्यते तस्मै यत्किमपि दातव्यमिति। अस्माकं शक्त्यनुसारेण यत्किञ्चित् दातव्यमस्ति इति तत्र शास्त्रं वर्तते। यज्ञे तपसि दाने च स्थितिः। यज्ञे स्थितिः, तपसि स्थितिः, तपसि निष्ठा। स्थितिः इत्युक्ते निष्ठा। एवमेव दाने स्थितिः, न केवलं पर्वदिनेषु अपि तु सर्वेषु दिनेषु सर्वेषु प्रान्तेषु इत्यपि वा। अस्माकं यज्ञदृष्ट्या अस्माभिः यज्ञदृष्ट्या कर्म करणीयम्। एवमेव तपसि स्थितिः अस्माकं स्वभावः भवतु, एवमेव दानशीलता अस्माकं स्वभावः भवतु इति अत्र विषयः। एवम् अध्यायस्य, सम्पूर्णस्य अध्यायस्य
यदि वयं सन्देशः कः अत्र अध्यायस्य सन्देशः कः इति पश्यामः चेत् यद्यपि शास्त्रज्ञानं नास्ति तथापि मनुष्यस्य यद्यपि अनेके मनुष्याः शास्त्रं न जानन्ति यद्यपि शास्त्रज्ञानं नास्ति तथापि श्रद्धया करोति चेत् तत्र चित्तशुद्धिं प्राप्नोति इति अत्र विषयः श्रद्धया करोतु इति तत्र उपदेशः कृतः तामसीं प्रकृतिमाश्रित्य श्रद्धया कदापि यद्यपि शास्त्रज्ञानं नास्ति तथापि सात्विकीं श्रद्धामाश्रित्य सात्विकीं श्रद्धा तत्रापि सात्विकी राजसी तामसी इति वर्तते खलु सात्विकीं श्रद्धामाश्रित्य यज्ञ दान तपांसि करोति चेत् तत्र चित्तशुद्धिं प्राप्नोति इति परन्तु राजसीं तामसीं प्रकृतिमाश्रित्य शास्त्रं ज्ञात्वा शास्त्रविधानेन कर्माणि करोति शास्त्रोक्तविधानेन कर्माणि करोति चेदपि तत् फलं दुःखाय एव भवति फलं सुखाय न भवति फलं प्राप्नोति कस्मात् कारणात् इत्युक्ते राक्षसाः अपि तपः आचरन्ति खलु रावणः हिरण्यकशिपु इत्यादि जनाः अपि तपः आचरित्वा वरान् प्राप्नुवन्ति खलु ते अपि फलं प्राप्नुवन्ति परन्तु फलं दुःखाय एव भवति अन्ततो गत्वा दुःखाय एव भवति परन्तु सात्विक्या श्रद्धया यदा करोति तदानीं फलं कर्मकरणकाले क्लेशाय भवति परन्तु फलं सुखाय एव भवति राजस्या श्रद्धया तामस्या श्रद्धया शास्त्रोक्तविधानेन कर्माणि करोति चेदपि फलं दुःखाय एव भवति इति अत्र ज्ञातव्यः विषयः एवम् अस्य अयमध्यायः मम दृष्ट्या आधुनिककालीनानां जनानां सर्वेषां कृते अत्यन्तम् आदरणीयः अनुसरणीयः ज्ञातव्यः अध्यायः इति मम मतिः अत्र समापयामः कश्चित् प्रश्नः वर्तते वा धन्यवादः आचार्य। श्रीनिवासन् प्रश्नः प्रश्नाः नास्ति न सन्ति आचार्य। तर्हि विरमामः हरिः ओम् तत्सत्